हरी बोलो हरी हरी बोलो हरी बोलो हरी हरी बोलो हरी हरी बोलो हरी बोलो हरी हरी बोलो हरी हरी बोलो ग्रंथो योगिनश्चैन पश्रुतात्मा नमस्थितौ चक्रो प्राकृतात्मानो नय्य पश्यन्ति चेतसः तदा दिक्तं गतं तेजो जगदभासयतेऽखिलं गच्छन् रामसि गच्छाग्नोदत्तेजविद्धिमानगा रामाविश्वजभोगानि धारयामि हमोजसा पुष्णामि चौषधी सर्वा सोमभूत्वार्थात्मकः अहं वैश्वानरो भूत्वा प्राणिनां देहमास्थितः प्राणपानसमायुक्तामतमन्यं चतुर्विधं सर्वश्चिताहं हृदि सन्निविष्टो मनःस्मृतिज्ञानपपोहनं च वेदैश्च सर्वैरहमेव विद्यो वेदान्तवेदविदेव चाहं वावैनं पुरुषो लोके क्षरश्चाक्षर एव च क्षरः सर्वाणि भूतानि ततस्तोऽक्षर उच्यते उत्तमः पुरुषस्तव्य परमात्मेतुधावतः यो लोकोत्रयमाविश्य विभक्तावय ईश्वरमक्षरादपिचोत्तमः अतस्ति लोकवेदैः कृष्णार्जुनसंवादे पुरुषोत्तमयोगनाम पञ्चदशोऽध्यायः कृष्णाय वासुदेवाय देवकीनन्दू हरिः ओम्।